महाकायः सर्वकर्मावबोधकः लोहितो लोहितांगश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमाचयेत् पश्चाद्वामपादेन संसृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहितांगश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमाचयेत् पश्चाद्वामपादेन संसृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहितांगश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं
भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽत्यतुष्टो भूयात् सदा मम मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमाचयेत् पश्चाद्वामपादेन संसृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽत्यतुष्टो भूयात् सदा मम मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमाचयेत् पश्चाद्वामपादेन संसृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽत्यतुष्टो भूयात् सदा मम मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः
वपुः प्रभुः। एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम्। रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा। ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमाचयेत् पश्चाद्वामपादेन संसृशन्। एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत्। भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति। येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती। शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः। लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः। अङ्गारकोऽयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः। एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम्। रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा। ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमाचयेत् पश्चाद्वामपादेन संसृशन्। एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत्। भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति। येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती। शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः। लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः। अङ्गारकोऽयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः। एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम्। रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा। ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमाचयेत् पश्चाद्वामपादेन संसृशन्। एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत्। भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति।
सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमाचयेत् पश्चाद्वामपादेन संसृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्यतुष्टो भूयात् सदा मम मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमाचयेत् पश्चाद्वामपादेन संसृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्यतुष्टो भूयात् सदा मम मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा
सन्देहो ऋणहीनो धनी भवेत्। भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति। येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती। शत्रवश्च हता येन भौमेन महितात्मना। सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम।